अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्। छलं नाम किं? कतिविधं? सोदाहरणं प्रतिपादयता। वक्त्रा प्रयुक्तस्य शब्दस्य अविवक्षितम् अर्थान्तरं परिकल्प्य अन्येन जनेन दूषणाभिधानं छलम् इत्युच्यते। वचनविघातो अर्थविकल्पोपपत्यात् छलम् इति न्यायसूत्रम्। छलं त्रिविधं। वाक्छलं, सामान्यच्छलम्, उपचारच्छलम् इति। वाक्छलम् अभिधावृत्तिव्यत्ययेन दूषणाभिधानं वाक्छलम्। एकं शक्यार्थं बोधयितुं प्रयुक्तस्य नानार्थकस्य पदस्य अन्यं शक्यार्थं परिकल्प्य दूषणं वाक्छलम् इत्यर्थः। यथा केनचित् पुरुषेण आगतः नवकम्बलोऽयं देवदत्तः इति नूतनार्थाभिप्रायेण नवशब्दे प्रयुक्ते सति छलवादी अन्यः पुरुषः नवशब्दस्य नवत्वसङ्ख्यार्थं परिकल्प्य तद्वाक्यं निषेधति। कुतः अस्य दरिद्रस्य नवकम्बलाः यस्य एकोऽपि दुर्लभः इति। एवं केनचित् पुरुषेण गौः विषाणी इति धेनुरिति अभिप्रायेण गोशब्दे प्रयुक्ते सति अन्यः जनः गोशब्दस्य बाणम् इत्यर्थं परिकल्प्य दूषयति। कुतः बाणस्य विषाणम् इति। गोशब्दस्य स्वर्गः, बाणः, धेनुः इत्यादयः बहवः अर्थाः सन्ति। स्वर्गेषु पशुवाग्वज्र दिङ्नेत्र घृणिभूजले लक्ष्यदृष्ट्या स्त्रियां पुंसि गौः इति। एवं श्वेतो धावति इति श्वेतरूपवतः कस्यचित् अश्वादेः धावनम् इत्यभिप्रायेण वाक्यप्रयोगे सति श्वा इतः धावति इत्यर्थं परिकल्प्य तस्य दूषणं श्वा इतो न धावति इति वाक्छलमेव। सामान्यच्छलम् तात्पर्यव्यत्ययेन दूषणाभिधानं सामान्यच्छलम्। एकेन तात्पर्येण प्रयुक्तस्य वाक्यस्य तात्पर्यान्तरम् आदाय दूषणं सामान्यच्छलम् इत्यर्थः। यथा अस्मिन् ब्राह्मणे विद्याचरणसम्पत् अस्ति इति तात्पर्येण कश्चित् जनः वाक्यं प्रयुङ्क्ते असौ ब्राह्मणः विद्याचरणसम्पन्नः इति। एतत् श्रुत्वा छलवादी अन्यः पुरुषः तद्वाक्यस्य ब्राह्मण्यं विद्याचरणसम्पत्तेः हेतुः इति तात्पर्यं परिकल्प्य प्रतिषेधति। व्रात्ये अपि विद्याचरणसम्पत् भवेत्, व्रात्योऽपि ब्राह्मणः स्यात् इति। अत्र व्रात्यशब्दस्य संस्कारहीनः इत्यर्थः। एवम् एतत् क्षेत्रं प्रशस्तम् इत्यभिप्रायेण केनचित् पुरुषेण सम्भवन्ति अस्मिन् क्षेत्रे शालयः इति वाक्यप्रयोगे कृते सति अस्मिन् क्षेत्रे बीजात् शाल्युत्पादः विधीयते इति अभिप्रायं प्रकल्प्य अन्यः जनः दूषयति अस्मिन् क्षेत्रे शालयः न उत्पन्नाः इति। उपचारच्छलम् लक्षणावृत्तिव्यत्ययेन दूषणाभिधानम् उपचारच्छलम्। लक्ष्यार्थं बोधयितुं प्रयुक्तस्य पदस्य शक्यार्थमादाय दूषणम् उपचारच्छलम् इत्यर्थः। यथा कश्चन पुरुषः मञ्चपदात् लक्षणया मञ्चस्थपुरुषं बोधयितुं मञ्चाः क्रोशन्ति इति वाक्यं प्रयुङ्क्ते। तत् श्रुत्वा छलवादी अन्यः कश्चित् जनः मञ्चपदस्य शक्यार्थं मञ्चं परिकल्प्य तदुक्तिं प्रतिषेधति। कथं काष्ठमयाः अचेतनाः मञ्चाः क्रोशन्ति इति। एवं गङ्गापदात् लक्षणया तीरबोधनाय गङ्गायां घोषः इति वाक्यप्रयोगे कृते सति अन्यः जनः गङ्गापदस्य शक्यार्थं प्रवाहं परिकल्प्य तद्वाक्यं दूषयति। प्रवाहे कथं घोषः तिष्ठति इति। निग्रहस्थानं नाम किं? कतिविधं? पराजयनिमित्तं निग्रहस्थानम् इत्युच्यते। विप्रतिपत्तिरप्रतिपत्तिश्च निग्रहस्थानम् इति न्यायसूत्रम्। निग्रहस्थानं 22 विधम्।
प्रतिज्ञाहानिः प्रतिज्ञान्तरं प्रतिज्ञाविरोधः प्रतिज्ञासन्न्यासः हेत्वन्तरम् अर्थान्तरं निरर्थकम् अविज्ञातार्थकम् अपार्थकम् अप्राप्तकालं न्यूनम् अधिकं पुनरुक्तम् अननुभाषणम् अज्ञानम् अप्रतिभा विक्षेपः मतानुज्ञा पर्यनुयोज्योपेक्षणं निरनुयोज्यानुयोगः अपसिद्धान्तः हेत्वाभासः इति। प्रतिज्ञाहानिः नाम का कतिविधा सोदाहरणं निरूपयत। प्रतिज्ञाहानिः नाम विशिष्य प्रतिज्ञातं पक्षादिकं परित्यज्य अन्यस्य परिग्रहः। सा च प्रतिज्ञाहानिः त्रिधा पक्षहानिः साध्यहानिः हेतुहानिः इति। पक्षहानिः वादिना पार्थिवपरमाणुः रूपादिमान् रूपादिमद्द्रव्य आरम्भकत्वात् इत्यनुमानं प्रयुज्यते। ततः प्रतिवादी परमाणोः असिद्धत्वात् पक्ष अप्रसिद्धिः इति दूषयति। ततः वादिना अस्तु तर्हि तन्त्ववयवः रूपादिमान् रूपादिमद्द्रव्य आरम्भकत्वात् इति प्रयोगः पक्षहानिः भवति। साध्यहानिः वादिना सुखदुःखप्राप्तिः ईश्वराधीना प्रयत्नाधीनत्वाभावात् इति प्रतिज्ञा क्रियते। ततः प्रतिवादी दूषयति ईश्वरस्य असिद्धत्वात् ईश्वराधीनत्वं साध्यम् अप्रसिद्धमेव इति। ततः वादी अस्तु तर्हि सुखदुःखप्राप्तिः अदृष्टाधीना इति अभिधत्ते। एषा साध्यहानिः। हेतुहानिः वादी वाक्यं प्रयुङ्क्ते अदृष्टं विनाशी गुणत्वात् इति। ततः प्रतिवादी दूषयति गगनगते एकत्वादौ व्यभिचरितः अयं हेतुः इति। ततश्च वादी कथयति अदृष्टं विनाशी जन्यत्वात् इति। एषा हेतुहानिः। प्रतिज्ञान्तरं नाम किं सोदाहरणं निरूपयत। प्रतिज्ञान्तरं नाम परोक्तदोष उद्दिधीर्षया पूर्वानुक्तविशेषणविशिष्टतया प्रतिज्ञातार्थकथनं। यथा वादिना न्यायप्रयोगः कृतः तत्त्वज्ञानं दुःखनिवर्तकं मिथ्याज्ञाननिवर्तकत्वात् इति। ततः प्रतिवादिना दूषणं कृतम् अध्ययनाधीनस्य शाब्दस्य तत्त्वज्ञानस्य दुःखनिवर्तकत्वं नास्ति इति। ततः वादिना अभिधीयते साक्षात्कारात्मकं तत्त्वज्ञानं दुःखनिवर्तकं मिथ्याज्ञाननिवर्तकत्वात् इति। प्रतिज्ञाविरोधो नाम कः सोदाहरणं दर्शयत। प्रतिज्ञाविरोधो नाम वादिना स्वोक्तसाध्यविरुद्धहेतुकथनं। यथा जलं गुणभिन्नं रूपभेदाभावात् इति। अत्र साध्यं गुणभेदः तद्विरुद्धहेतुः रूपभेदाभावः। प्रतिज्ञासन्न्यासो नाम कः सोदाहरणम् उपदर्शयत। प्रतिज्ञासन्न्यासो नाम वादिना स्वोक्तसाध्यादेः प्रतिवादिना दूषणे कृते तत्साध्यादेः अपलापः। यथा वादी प्रतिज्ञां कुरुते मेघः सावयवः ऐन्द्रियकत्वात् यथा घटः इति। ततः प्रतिवादी व्यभिचारदोषम् आपादयति सामान्यम् ऐन्द्रियकमपि निरवयवं दृश्यते इति। ततः वादी मेघः सावयवः इति कः आह नाहम् अब्रवम् इति अपलपति। हेत्वन्तरं नाम किं सोदाहरणं निरूपयत। वादिना उक्तहेतोः अन्येन दूषणे कृते सति वादिना तत्र विशेषणान्तरस्य उपादानम्। यथा वादिना कृतः न्यायप्रयोगः तारागणः विनाशी बाह्येन्द्रियजन्यप्रत्यक्षविषयत्वात् इति। ततः प्रतिवादी दूषयति उक्त अनुमानस्य सामान्ये व्यभिचारः इति। ततः वादी अभिधत्ते तारागणः विनाशी सामान्यवत्वे सति बाह्येन्द्रियजन्यप्रत्यक्षविषयत्वात् इति। अर्थान्तरं नाम किं सोदाहरणम् उपवर्णयत। अर्थान्तरं नाम प्रकृत अनुपयुक्त अर्थस्य अभिधानम्। यथा वादी न्यायं प्रयुङ्क्ते भूमिः पतनस्वरूपयोग्या गुरुत्वात् इति।
प्रतिवादी ब्रवीति हिनोतेः तुन् प्रत्यये हेतुशब्दः निष्पन्नः इति। निरर्थकं नाम किं? सोदाहरणं निरूपयत। निरर्थकं नाम अवाचकशब्दप्रयोगः। यथा वादिना क्रियाविभागजनिका कपटथत्वात् जपगडदशवत् इति वाक्यप्रयोगः। अविज्ञातार्थं नाम किं? सोदाहरणम् उपवर्णयत। अविज्ञातार्थं नाम वादिना त्रिः अभिहितस्यापि प्रतिवादिना परिषदा च अविज्ञातार्थकस्य शब्दस्य प्रयोगः। यथा वादिना क्रियमाणः भूस्तनं हिमभेषजवत् इत्यादि प्रयोगः। एवं क्लिष्टान्वयस्य त्वरितोच्चरितस्य वा शब्दस्य प्रयोगः अपि अविज्ञातार्थं भवति। अपार्थकं नाम किं? निरूपयत। अपार्थकं परस्पर अनन्वितार्थकपदानां प्रयोगः। यथा वादकथायां दशदाडिमानि षट् अपूपाः अर्को वह्निः मयूरः पिकः इति वाक्योच्चारणम्। अप्राप्तकालं नाम किं? सोदाहरणं प्रतिपादयत। अप्राप्तकालं नाम अवयवानां व्युत्क्रमेण अभिधानं। यथा यो यो धूमवान् स स वह्निमान्, पर्वतो वह्निमान् धूमात् तस्मात् तथा, तथा च अयम् इति उदाहरणप्रतिज्ञाहेतुनिगमन उपनयक्रमेण अवयवानां कथनम्। न्यूनं नाम किं? सोदाहरणं निरूपयत। न्यूनं नाम यत्किञ्चिदवयवं परित्यज्य अवयवानां प्रयोगः। यथा उदाहरणं परित्यज्य अवशिष्ट अवयवानां चतुर्णाम् अभिधानं। पर्वतो वह्निमान् धूमात् तथा च अयं तस्मात् तथा इति। अधिकं नाम किं? निरूपयत। अधिकं नाम अधिकहेत्वादि अभिधानम्। यथा वायुः द्रव्यं चलनात् स्पर्शवत्वात् इत्यभिधानम्। पुनरुक्तं नाम किं? सोदाहरणं दर्शयत। पुनरुक्तं नाम अभिहितस्य शब्दस्य तदर्थकशब्दान्तरस्य वा पुनरभिधानम्। यथा पाषाणो गन्धवान् पृथिवीत्वात्, पाषाणो गन्धवान् पृथिवीत्वात् इति शब्दतः पुनरुक्तिः। द्व्यणुकम् अनित्यं, त्र्यणुकावयवः विनाशी इति अर्थतः पुनरुक्तिः। अननुभाषणं नाम किम्? अननुभाषणं नाम परिषदा विज्ञातार्थस्य प्रतिवादिना त्रिः अभिहितस्यापि शब्दस्य वादिना अप्रत्युच्चारणम्। स्फुरदुत्तरस्यापि प्रतिवादिनः सभाक्षोभेण वाक्कुण्ठत्वेन वा अनुभाषणाभावः अननुभाषणम् इत्यर्थः। अज्ञानं नाम किं? निरूपयत। अज्ञानं परिषदा विज्ञातस्य वादिना त्रिः अभिहितस्यापि वाक्यार्थस्य अविज्ञानम्। यथा न मया ज्ञायते इति प्रतिवादिना स्व अज्ञान आविष्करणम्। अप्रतिभा नाम का? अप्रतिभा वादिना उक्तम् उत्तरार्हं बुद्ध्वापि उत्तरस्य अस्फूर्तिवशात् तूष्णीं भावः। विक्षेपो नाम कः? विक्षेपः नाम असम्भवत्कालान्तरकार्यव्यासङ्गमुद्भाव्य प्रतिवादिनः कथाविच्छेदः। यथा कथां प्रस्तुत्य इदं मे करणीयम् अपहीयते, तस्मिन् अवसिते पश्चात् कथयामि, नासिकया मे कण्ठः अवरुद्धः इत्यभिधाय कथाविच्छेदनम्। मतानुज्ञा नाम का? मतानुज्ञा वादिना स्वपक्षे प्रतिवादिना आपादितदोषम् अनुधृत्य परपक्षे दोषस्य अभिधानम्। यथा वादी प्रयुङ्क्ते न्यायम् आत्मा परममहत्परिमाणवान् नित्यत्वात् इति। ततश्च प्रतिवादी दूषयति उक्तानुमानं परमाणुषु व्यभिचारदोषग्रस्तम् इति। ततश्च वादी आत्मा न परममहत्परिमाणवान् लोकान्तरगमनात् इति भवदभिप्रेतमनुमानम् असिद्धिदोषग्रस्तम् इत्यापादयति।
पर्यनुयोज्योपेक्षणं नाम किम्? पर्यनुयोज्योपेक्षणं नाम वादिनः निग्रहस्थानसत्त्वेऽपि प्रतिवादिना निग्रहस्थान अनुद्भावनम्। यथा वादिना पर्वतो धूमवान् वह्नेः इति प्रयोगे कृतेऽपि प्रतिवादिना तत्र हेत्वाभासस्य अनुद्भावनम्। निरनुयोज्यानुयोगो नाम कः? निरनुयोज्यानुयोगः नाम वादिना उक्त अनुमाने निग्रहस्थान अभावेऽपि तत्र प्रतिवादिना निग्रहस्थानस्य आपादनम्। यथा वादिना पर्वतो वह्निमान् धूमात् इति प्रयोगे कृते प्रतिवादिना तत्र अविद्यमानस्यापि हेत्वाभासस्य आपादनम्। अपसिद्धान्तो नाम कः? सोदाहरणं निरूपयत। अपसिद्धान्तो नाम एकं सिद्धान्तम् आश्रित्य कथाप्रवृत्तौ तद्विरुद्धसिद्धान्तम् अवलम्ब्य उत्तरदानम्। यथा सांख्यः असतः न उत्पत्तिः सतः न प्रध्वंसः इति सिद्धान्तं प्रतिज्ञाय अनुमानं प्रयुङ्क्ते। व्यक्तम् एकप्रकृतिकं विकारत्वात् घटकलशादिवत् इति। अत्र का प्रकृतिः को विकारः इति प्रतिवादिना नैयायिकेन प्रश्नः कृतः। ततश्च वादिना सांख्येन यस्मिन् धर्मिण्यवस्थिते एकधर्मनिवृत्तौ धर्मान्तरमुत्पद्यते सा प्रकृतिः। यो धर्मो निवर्तते उत्पाद्यते च सः विकारः इति असत्कार्यवादिन्यायमतम् अवलम्ब्य उत्तरं दीयते। प्रतिवादी नैयायिकः वदति अपसिद्धान्तः। तव मते असतः न उत्पत्तिः सतो न विनाशः, किन्तु विकारस्य कार्यस्य आविर्भाव तिरोभाव मात्रम् इति। जातिः नाम का? कतिविधा? परप्रतिषेधाय प्रयुक्तं प्रतिषेध असमर्थम् उत्तरवाक्यं जातिः। कथायां वादिना स्थापनाहेतौ प्रयुक्ते सति प्रतिवादिना तत्प्रतिषेधबुद्ध्या प्रयुक्तं प्रतिरोध असमर्थम् उत्तरं जातिः इत्युच्यते। यदा वादिना प्रयुक्तं स्थापनाहेतुं प्रतिवादी साध्विति मन्यते तदा सः लाभपूजाख्यातिकामः सन् जातिं प्रयुङ्क्ते। कदाचिदयं जात्युत्तरेण आकुलीकृतः सन् उत्तरं न प्रतिपद्येत, उत्तर अप्रतिपत्त्या च निगृह्येत, ततश्च मे विजयः एव स्यात्। जातेः अनभिधाने तु मम पराजयः स्यात्, तस्मात् सन्देहस्य उत्पादनं वरम् इति। जातिः चतुर्विंशतिविधा। साधर्म्यसमा, वैधर्म्यसमा, उत्कर्षसमा, अपकर्षसमा, वर्ण्यसमा, अवर्ण्यसमा, विकल्पसमा, साध्यसमा, प्राप्तिसमा, अप्राप्तिसमा, प्रसंगसमा, प्रतिदृष्टान्तसमा, अनुत्पत्तिसमा, संशयसमा, प्रकरणसमा, अहेतुसमा, अर्थापत्तिसमा, अविशेषसमा, उपपत्तिसमा, उपलब्धिसमा, अनुपलब्धिसमा, नित्यसमा, अनित्यसमा, कार्यसमा इति। साधर्म्यसमा जातिं सोदाहरणं निरूपयत। साधर्म्यसमा नाम पक्षे केनचित् विपक्षसाधर्म्येण साध्याभाव आपादकम् उत्तरम्। वादी वाक्यं प्रयुङ्क्ते अयं भूखण्डः विनाशी सावयवत्वात् घटवत् इति। प्रतिवादी दूषयति भूखण्डः उत्कृष्टमहत्त्वेन रूपेण आकाशसधर्मा भवति, अतः भूखण्डः आकाशवत् अविनाशी कुतो न इति। अत्र उत्कृष्टमहत्त्वम् आकाशे सागरे उभयत्रापि अस्ति इति। अत्र भूखण्डः अविनाशी उत्कृष्टमहत्त्वात् आकाशवत् इति प्रतिवादिनः अभिप्रेतम् अनुमानम्। तच्च विनाशिनि घटत्वादौ व्यभिचारग्रस्तत्वात् दुष्टम्। अत्र साध्यम् अविनाशित्वं, साध्याभावः विनाशित्वम्। तद्वति घटे उत्कृष्टमहत्त्वं वर्तते। कपालमहत्त्वापेक्षया उत्कृष्टमहत्त्वस्य घटे विद्यमानत्वात् इति। अतः प्रतिवादिनः इदमुत्तरम् असत्। वैधर्म्यसमाजातिं सोदाहरणं प्रतिपादयत।
वैधर्म्यसमा पक्षे केनचित् दृष्टान्तवैधर्म्येण साध्याभाव आपादकम् उत्तरम्। वादी वाक्यं प्रयुङ्क्ते सागरः विनाशी सावयवत्वात् घटवत् इति। प्रतिवादी दूषयति दृष्टान्तः घटः पार्थिवः पक्षः सागरस्तु जलीयः तथा च सागरस्य घटेन वैधर्म्यात् घटस्य विनाशित्वेपि सागरस्य अविनाशित्वमेव स्यात् इति। अत्र प्रतिवादिनः अभिप्रेतम् अनुमानं सागरः अविनाशी जलीयत्वात् यन्नैवं तन्नैवं यथा घटः इति। तच्च अनुमानं हिमकरकादौ व्यभिचरितम्। साध्यम् अविनाशित्वं तदभावः विनाशित्वं तद्वति हिमकरकादौ जलीयत्वम् अस्ति इति। किञ्च अनुमानप्रयोगस्थले पक्षस्य हेतुमत्वेन रूपेण दृष्टान्तसाधर्म्यम् अपेक्ष्यते न तु अन्येन रूपेण। प्रकृते पक्षीभूतस्य सागरस्य हेतुभूतेन सावयवत्वेन रूपेण दृष्टान्तघटसाधर्म्यम् अस्त्येव। अतः प्रतिवादिनः इदमुत्तरम् असत्। उत्कर्षसमाजातिं सोदाहरणं निरूपयत। उत्कर्षसमा नाम दृष्टान्तगतस्य धर्मान्तरस्य पक्षे आपादनम्। वादी वाक्यं प्रयुङ्क्ते हिमालयः विनाशी सावयवत्वात् घटवत् इति। प्रतिवादी दूषयति घटवत् हिमालयः विनाशी चेत् घटवत् जलाहरणकरणमपि भवतु हिमालयः इति। दृष्टान्तधर्मं जलाहरणयोग्यत्वं पक्षे आपादयति। अत्र हिमालयः जलाहरणयोग्यः सावयवत्वात् घटवत् इत्यनुमानं प्रतिवादिनः अभिप्रेतम्। तच्च प्रत्यक्षप्रमाणेन चक्षुरादिना बाधितम्। अतः प्रतिवादिनः इदमुत्तरम् असत्। अपकर्षसमाजातिं सोदाहरणम् उपवर्णयत। अपकर्षसमा दृष्टान्ते अवर्तमानस्य पक्षगतस्य धर्मान्तरस्य पक्षे विरह आपादनम्। वादी वाक्यं प्रयुङ्क्ते अंकुरः सकर्तृकः जन्यत्वात् घटवत् इति। प्रतिवादी दूषयति घटवदेव अंकुरः संरोहणशून्यः भवतु इति। अत्र अंकुरस्य संरोहणशून्यत्वं प्रत्यक्षप्रमाणेन बाधितम्। अतः प्रतिवादिनः इदम् उत्तरम् असत्।